राम राम राम। प्रणव महोदय, श्रूयते वा? श्रूयते। सर्वेभ्यः स्वागतम्। अष्टाध्याय्याः एकादशः कक्ष्यामध्ये सर्वेषां स्वागतम्। टुडे इस् द 11th क्लास् आफ् अष्टाध्यायी। लेट् अस् टेल् द ध्यान श्लोकास् and proceed further. येनाक्षरसमाम्नायमधिगम्यमहेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्च ज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्, अथ माहेश्वराणि सूत्राणि आ इ ऊण् ऋ लृक् एवोङ् ऐ औच् हयवरट् लण् ञमगणनं जभै घडधश् जबगडदश् ख फ छ ठ थ छट तव कपै शशसर हल इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः, प्रथमोऽध्यायः, प्रथमः पादः। अद्य के वक्तुमिच्छन्ति कृपया हस्तम् उपरि कुर्वन्तु। श्रुति भगिनी, एकनिमिषम्। श्रुति भगिनी उपरि गतवती। ओके ओके, अखिला भगिनी, अखिला नमस्ते महोदय। पुत्री वदति। आ पुत्र्याः नाम? श्वेता। श्वेता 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 वृद्धिरादै च अदें गुणः इको गुण वृद्धि न धातु लोप अर्ध धातुके इति च दीदीवे वीटां हलोनन्तरा संयोगः मुखनासिका वचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाज्जलौ ईदूदे द्विवचनं प्रगृह्यम् अध सोमाद् शे निपात एका जनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनाशे उन्यः ऊं ईदूतौ च सप्तं यत्ते दाधा ग्वदा आद्यन्तवते कस्मिन् तरप्तमपौगः बहुगणवतुडति संख्या श्नान्ता षट् डति च तप्तवतु निष्ठा सर्वादीनि सर्वनामानि विभाषादिक्समासे बहुव्रीहौ न बहुव्रीहौ तृतीया समासे द्वन्द्वे च विभाषा झसि प्रथमचरमदयाल्पार्थगतिपयने माश्च पूर्वपरावर दक्षिणोन्तरापराधराणि व्यवस्थायामसंज्ञायां स्वमज्ञातिधनाख्यायाम् अन्तरं बहिर्योगोपसंयानयोः स्वरादिनिपातमव्ययं तद्दितश्चात् सर्वविभक्तिः कृण्मे जन्तः त्वातो शुङ्कसुनः अव्ययी भावश्च श्रीसर्वनामस्थानं सुडनपुंसकस्य न वेति विभाषा इज्ञन सम्प्रसारणम् आद्यन्तौ चकितौ मितचोन्त्यात् परः ए च इग्रस्वादेशे षष्टिस्थाने योग स्थानेन्तरतमः उरण्ड्रपरः अलोन्त्यस्य
अलोन्त्यस्य निच्च आदेपरस्य अनेकाचित् सर्वस्य स्थानिवदादेशो नल् विदौ अचपरस्मिन् पूर्व विदौ नपदान्तद्विर्वचनवरेयलोप स्वरसवर्णानुस्वार दीर्घजश्च विदिषु द्विर्वचनेचि अदर्शनलोपः. अस्तु, सो षष्टिपर्यन्तम् उक्तवती. उत्तमम् उत्तमम्, धन्यवादः धन्यवादः. प्रिया सन्तानकृष्णन् नमस्ते. हा, वृद्धिरादैच् अदेङ्गुणः इको गुणवृद्धि न धातुलोप आर्धधातुके ङिति च दीधीवे वीटां हलोऽनन्तरा संयोगः मुखनासिका वचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाज्झलौ ईदूदे द्विवचनं प्रगृह्यम् अदसोमात् शे निपात एका जनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनाशे उयः ऊं ईदूतौ च सप्तं यर्थे दाधाघ्वदाप् आद्यन्तवदेकस्मिन् दट्स् आल् महोदय. Twenty. Okay, I have made a note of it. Dhanyavadaha. Abhay Singh. Adhyantavade kasmin. Adhyantavade kasmin. Taraptamupaugaha. Bahuganavatu dati sankhya. Shnantashat dati cha. Tattvatu nishtha. Sarvadini sarvanamani. Vibhashadik samase bahu vrihau. Na bahu vrihau. तृतीया समासे द्वंद्वे च विभाषाजसि प्रथम प्रथम चरमतया अल्पार्ध कतिपय नेमाश्च पूर्व परावर दक्षिणोत्तरा पराधराणि व्यवस्थायाम संज्ञायाम समज्ञाति धनाख्यायाम तद्दित अंतरम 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 बहिर्योगोपसंव्यानयोः स्वरादि निपातम अव्ययम् तद्दितश्चा सर्वविभक्तिः कृन्मे जन्तः त्वा तोऽसुन् कसुनः अव्ययी भावश्च शी सर्वनाम स्थानम् सुडनपुंसकस्य नवेति विभाषा इग्यणः सम्प्रसारणम् आद्यन्तौ टकितौ मिदुचोऽन्त्यात् परः एच इघ्रस्वादेशे षष्ठीस्थाने स्थाने योगा स्थाने अंतरतमः उरन् रपरः अलो अन्त्यस्य नीच्च आदेह परस्य अनेकालशित सर्वस्य स्थानिवद आदेशो अनल विधो एत अचः परस्मिन् पूर्व विधो न पदांत द्विर्वचने वरे यलोप सवर्ण स्वर सवर्णानुस्वार दीर्घ जश्चर विधिषु द्विर्वचने चि अदर्शनं लोपः प्रत्ययस्य लुक्ष्लु लुपः अत्रे महोदय. हाँ ओके, धन्यवादः. सो 1 to 60 आपने किया है? यस महोदय. धन्यवाद धन्यवाद. हेमा हरिहरन् सॉरी हेमा हरिहरन् Hema Hariharan, you want to say, tell? Okay. Hello, Namaste, sir. Hema, wa? Hema, just now I have joined today. Okay. That's why I just. You know how to tell these sutras? Okay, from. You have by hearted them?
No, I am just studying now. Up to 20 I have bioted. Okay. I'm just learning. Please tell up to 20. Or next class you can tell. If you are not comfortable, okay. Next class. Okay, thank you. Thank you. Thank you. Bandaru Vishwanath. Pratyasya lukshlupaha pratyaya lope pratyaya lakshanam nalumatangasya achontyaditi nalumatangasya tadanantaram achontyaditi alontyat purva upatha tasmin niti nirdishte purvasya tasmadityuttarasya swamrupam shabdasya shabda samhya anudit savarnasya cha pratyayah tat taparastat kalasya adirantyena saheta yena vidhistadantasya vriddhiryasya cha madistad vriddham yadadini cha en pracham deshe. Uttamam. So yesterday how much did you tell Vaishnavina your name? My name is Kalyani, sir. Kalyani, okay. Kalyani, how many sutras you told yesterday or previously? I told all, I mean, I know all, sir. All seven. Okay, okay. Thank you. Dhanyavada. Thank you, sir. Thank you. Ruma Bhagini, Pratyayasya Lukshlu Lupaha. Pratyasya lukshlu lupaha pratyelope pratyelakshanam nalumatangasya achontyaditi alontyat purva upada tasminniti nirdishte purvasya tasmadityuttarasya swamrupam shabdasya shabdasajnya anudit savarnasya cha pratyaha taparastatkalasya adirantena saheta ena vidistadantasya vriddhir yasya chamadistad vriddham tyadyadini cha eng pracham deshe. So Uma Bhagini, you know the full 75, right? You have recited once. Aam mahodaya. Astu, dhanyavada. Astu. Sarvesh mahodaya. Hello. Sarvesh. Sir, I have bioted 20 only. 20, okay. Do you want to tell that? But there is some background noise. Sir, no? There is some background noise. Now tell. Into the second pada. I will ask more people from tomorrow. I am making a note of people who are saying how many sutras. So from today I am making a note of them. So at the end, after everybody is telling, has told, after I have made a note, I will ask everybody on the class slowly one by one. So this, the purpose of this class is to memorize Ashtadhyayi. So if the purpose is not achieved, then there is no point in attending this class. So all of us must try at least 10 sutras per day, 5 sutras per day. We have to by heart. Request all of you to by heart these sutras. This will go a long way in improving your Sanskrit knowledge.
slowly. Thank you very much. So let us get into the second pada for today's class. Pranav Mahodaya. Okay, just 1 minute. I will see who else is there. Okay, we start. Gankutadibhyo ninite. Ninite. Gankutadibhyo ninite. Gankutadibhyo ninite. Vijayite. Vijayit, Vijayit. Vibhashornoh. Vibhashornoh, Vibhashornoh. Sarvadhatukamapit. Sarvadhatukamapit, Sarvadhatukamapit. Asanyogalitkit. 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 Indhi bhavati bhyancha. Indhi bhavati bhyancha. Indhi bhavati bhyancha. Mrida mrida gudha kusha klisha vada vasatva. Mrida mrida gudha kusha klisha vada vasatva. Mrida mrida gudha kusha klisha vada vasatva. Ruda vida musha grahi swapi prachasauscha. Ruda vida musha grahi swapi prachasauscha. Ruda vida musha grahi swapi prachasauscha. Iko jhal. Iko jhal. Iko jhal. Halantacha. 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 Lingsi chavatmane padeshu. Lingsi chavatmane padeshu. Lingsi chavatmane padeshu. Uscha. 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 Vagamaha. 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 Hanasiche. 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 Yamo gandhane. Yamo gandhane. Yamo gandhane. Vibhashopayamane. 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 Sthaghvoricha. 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 Naktvaset. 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 Nishthashing swidi midikshvidi drishaha. Nishthashing swidi midikshvidi drishaha. Nishthashing swidi midikshvidi drishaha. Mrishastitikshayam. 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 Udupadhat. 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 Bhavadi karmanoh. Bhavadi karmanoh. Bhavadi karmanoh. Anyatarasyam. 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 Udupadhat bhavadi karmanoh. Udupadhat bhavadi karmanoh. Udupadhat bhavadi karmanoh.
अन्यतरस्याम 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 पूर्णत्वाच पूर्णत्वाच नोपधात्थ लो नोपधात्थ नोपधात्थ फान्ताद्वा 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 वञ्ची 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 लुञ्चि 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 ऋतः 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 च च च ऋतश्च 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 लुञ्चृतश्च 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 वञ्चि लुञ्चृतश्च वञ्चि लुञ्चृतश्च वञ्चि लुञ्चृतश्च त्रिषि मृषि त्रिषि मृषि त्रिषि मृषि कृषेः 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 काश्यपस्य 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 रलोव्युपधात् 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 हलादेशंश्च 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 ऊकालः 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 अज्ह्रस्व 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 दीर्घप्लुतः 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 अज्ह्रस्व दीर्घप्लुतः अज्ह्रस्व दीर्घप्लुतः अज्ह्रस्व दीर्घप्लुतः अचश्च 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 उच्चैः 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 उदात्तः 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 नीचैरनुदात्तः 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 समाहारस्वरितः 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 तस्यादितः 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 उदात्तम् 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 अर्धह्रस्वम् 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 एकश्रुति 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 दूरात् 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 सम्बुद्धौ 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 यज्ञकर्मणि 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 अजप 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 न्यूङ्खसामसु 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 उच्चैः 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 उच्चैस्तराम् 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 वावषट्कारः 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 विभाषा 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 छन्दसि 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 न सुब्रह्म न सुब्रह्मण् न सुब्रह्मण्यायाम् न सुब्रह्मण्यायाम् न सुब्रह्मण्यायाम् स्वरितस्य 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 तूदात्तः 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 देवब्रह्मणोरनुदात्तः देवब्रह्मणोरनुदात्तः
देव ब्रह्मणोरणुदात्तः स्वरितात् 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 संहितायाम् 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 अनुदात्तानाम् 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 उदात्तस्वरित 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 परस्य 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 सन्नतरः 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 अपृक्त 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 एकाल् प्रत्ययः एकाल् प्रत्ययः एकाल् प्रत्ययः इति पाणिनीय सूत्रपाठे इति पाणिनीय सूत्रपाठे इति पाणिनीय सूत्रपाठे प्रथमाध्यायस्य द्वितीयः पादः प्रथमाध्यायस्य द्वितीयः पादः प्रथमाध्यायस्य द्वितीयः पादः येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वि विल् कण्टिन्यू दिस् इन् द नेक्स्ट् क्लास्. प्लीस् प्राक्टिस् सेकेण्ड् पादास् फस्ट् 20 सूत्रास्. ट्रै टु रीड् वर्ड् बै वर्ड्. टुमारो ऐ विल् टीच् इट् टुगेदर्. वि विल् सी हौ इट् गोस्. धन्यवादाः सर्वेभ्यः. राम राम राम.